श्री स्वामी समर्थ। जय जय स्वामी समर्थ। ओम नमः शिवाय। श्री शिव अष्टोत्तर शतनामावली। भगवान शंकराची 108 नावे। महाशिवरात्रीच्या दिवशी व अष्टोत्तर शतनामावली पठण करून शिवलिंगावरती बेलपत्राने अभिषेक करावा. भगवान शंकराचे 108 नामावलीचे जो भक्त नित्यस्मरण करतो, जाप करतो, त्याची सर्व पीडा दारिद्र्य दूर होते. साक्षात शिवशंकराची कृपा प्राप्त होते. तर माझा व्हिडिओ तुम्हाला आवडला तर नक्की लाईक करा, शेअर करा आणि सबस्क्राईब करा. आता आपण सुरू करूया. शिव अष्टोत्तर शतनामावली. ओम नमः शिवाय। ओम महेश्वराय नमः। ओम शंभवे नमः। ओम पिनाकिने नमः। ओम शशिशेखराय नमः। ओम वामदेवाय नमः। ओम विरूपाक्षाय नमः। ओम कपर्दिने नमः। ओम नीललोहिताय नमः। ओम शंकराय नमः। ओम शूलपाणाय नमः। ओम खट्वांगिने नमः। ओम विष्णुवल्लभाय नमः। ओम शिपिविष्टाय नमः। ओम अंबिकानाथाय नमः। ओम नीलकंठाय नमः। ओम भक्तवत्सलाय नमः। ओम भवाय नमः। ओम शर्वाय नमः। ओम त्रिलोकेशाय नमः। ओम शितिकंठाय नमः। ओम शिवप्रियाय नमः। ओम उग्राय नमः। ओम सर्वेश्वराय नमः। ओम कामराये नमः। ओम अंधकासुरसूदनाय नमः। ओम गंगाधराय नमः। ओम ललाटाक्षाय नमः। ओम कालकालाय नमः। ओम कृपानिधये नमः। ओम भीमाय नमः। ओम परशुहस्ताय नमः। ओम मृगपानाय नमः। ओम जटाधराय नमः। ओम कैलासवासिने नमः। ओम कवचिने नमः। ओम कठोराय नमः। ओम त्रिपुरातकाय नमः। ओम वृक्षांकाय नमः। ओम वृषभरुडाय नमः। ओम भस्मधूलितविग्रहाय नमः। ओम सामप्रियाय नमः। ओम स्वरमयाय नमः। ओम त्रयीमूर्ते नमः। ओम अनीश्वराय नमः। ओम सर्वज्ञाय नमः। ओम परमात्मने नमः। ओम सोमसूर्याग्निलोचनाय नमः। ओम हविषे नमः। ओम यज्ञमयाय नमः। ओम सोमाय नमः। ओम पंचवक्राय नमः। ओम सदाशिवाय नमः। ओम विश्वेश्वराय नमः। ओम वीरभद्राय नमः। ओम गणनाथाय नमः। ओम प्रजापतये नमः। ओम हिरण्यरेतसे नमः। ओम दुर्धर्षाय नमः। ओम गिरीशाय नमः। ओम भालचंद्राय नमः। ओम अनघाय नमः। ओम भुजंगभूषणाय नमः। ओम भर्गाय नमः। ओम गिरिधन्वने नमः। ओम गिरिप्रियाय नमः। ओम कृत्तिवाससे नमः। ओम पुरारातये नमः। ओम भगवते नमः। ओम प्रथमाधिपाय नमः। ओम मृत्युंजयाय नमः। ओम सूक्ष्मतनवे नमः। ओम जगद्व्यापिने नमः। ओम जगद्गुरवे नमः। ओम वेमकेशाय नमः। ओम महासेनजनकाय नमः। ओम चारुविक्रमाय नमः। ओम रुद्राय नमः। ओम भूतपतये नमः। ओम स्थानवे नमः। ओम अहिर्बुध्नाय नमः। ओम दिगंबराय नमः। ओम अष्टमूर्तये नमः। ओम अनेकात्मने नमः। ओम सात्विकाय नमः। ओम शुद्धविग्रहाय नमः। ओम शाश्वताय नमः। ओम खंडपरशवे नमः। ओम अजाय नमः। ओम पाशविमोचनाय नमः। ओम मृडाय नमः। ओम पशुपते नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ पुष्पदन्तभिदे नमः। ॐ अव्यग्राय नमः। ॐ दक्षाध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रभिदे नमः। ॐ अव्यक्त्याय नमः। ॐ सहस्रसाक्षाय नमः। ॐ सहस्रपदे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। श्री स्वामी समर्थ। जय जय स्वामी समर्थ। ओम नमः शिवाय।